देवी दुर्गा सप्तशति प्रथमोऽध्यायः मधुकैटभवधो नाम प्रथमोऽध्यायः अस्य श्रीप्रथमचरित्रस्य ब्रह्माऋषिः महाकाळीदेवता गायत्रीछन्दः नन्दाशक्तिः रक्तदन्तिकाबीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्धे प्रथमचरित्रजपे विनियोगः ध्यानं खड्गं चक्रगदेषु चापरिघां शूलं भुषुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाष्मदीर्तिमास्यपाददशकां सेवे महाकालिकाम् यामस्तौ स्त्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ಓಂ ನಮಶ್ಚಂಡಿ ಓಂ ಐಂ ಮಾರ್ಕಂಡೇಯ ಉವಾಚ ಸಾವರ್ಣಿ ಸೂರ್ಯತನೋ ಯೋಮನು ಕಥ್ಯತೆಷ್ಟ ನಿಶಾಮಯ ತದುತ್ಪತ್ತಿರಗದ ಮಮ ಮಹಾನು ಯಥಾಮನ್ವಂತರಾಧಿ ಸ ಬಭೂವ ಮಹಾಭಾ ಸಾವರ್ಸ್ತನೋ ರವೆ ಸ್ವಾಚಿಷೇಂತರೆ ಪೂರ್ವ ಚೈತ್ರವಂಶಸುಭವ ಸುರಥೋ ನಾಮ ರಾಜೂ ಸೇ ಕ್ಷಿತಿಮಂಡಲೇ ತಾಲಯತ ಸಮ್ಯಕ್ ಪ್ರಜಾ ಪುತ್ರನಿವನ್ ಬೂವು ಶತ್ುವೋ ಭೂಪ ಕೋಲಾಧ್ವಂಸಿ ಸೈರಭವದ ಯುದ್ಧ ಮತಿಪ್ರಬಲದಂಡಿ ನೂನೈರಿ ಸ ತೈರ್ಯುದೆ ಕೋಲಾಧ್ವಂಸಿರ್ಜಿ ತಪುರ ಮಾಯ ಅಜದೇಶಕ आक्रांत स महागस्तदा प्रबलिभर्बलिभर्दुष्टई दुर्बल दुरात्म कोशो बल चापहृत स्वपुरे त ततो मृगयाव्याजेन हृतस्वाम्य स भूपति हयमारुह्य जगाम गहनम वनम सतत्राश्रमद्राक्षीजवर्यधस प्राशांतस्वापदा कीर्ण मुनि शिष्योपशोभितं तस्ताव कञ्चित्सकालं च मुनिना तेन सकृतः इतश्चेतश्च विचरमस्तस्मिन् मुनिवराश्रमे सोचिन्तय तदा तत्र ममत्वा कृष्ट चेतना मत्पूर्वै पालितं पूर्वं मयहीनं पुरं हीतत् मग्रृत्यैस्तैर सदृृतेइह न जाने स प्रधानो मे हस्ति सदा मदः मम वैरिवशं यातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेऽद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तै कुर्वद्भिः सततं व्ययं सञ्चितः सुल्तिदुःखेन क्षयं कोशो गमिष्यति एकतच्चान्य सततम् चिन्तयामास पार्थिव त्र विप्राश्रमा वैश्यमेकं ददर्श सह कस्त्वं कस्व भूहेतु गमने कह सशोक दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपते प्रणयोदित प्रत्युवाच स तम वैश्य प्रश्रयावन वैश्य उच वैश्योह कुले वैश्योहमुत्त्पन्नों धनीकूले पुत्रदारेरस्त धनलोभाद साधु विहीनश्चनदारे इर मे धनम् वनमभ्यागतो दुखी निरस्तबंधु सोहम न वेदी पुत्राण कुशलाकुशलामिकं प्रवृत्म स्वजना चाराण चात्र संस्थित किं नु तुहे क्षेम्क्षेमं किन्नु सांत कथम ते किन्नु सृक्ता दुर्वृत्ता किन्नु मे सुताजोवाच यंलुग पुत्रदारादिबिर्दन तुभत स्नेहमध्नाति मानसम् वैश्य उच तथाभन स्मग्त वच करोमि न बध्नाति मम निष्ठुरता मन अय संज्य पितृस्नेहम धनलुब्धर्निरा पति स्वजन हादम च हाद मे मन किन्नाजा जानन महामते येम प्रवण चित्त विगुणेष्वि बंधुषु तेषां कृते मे निश्वासो दौर्मनस्यं च जायते करोमि किं यन्ना मनस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथान्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चित चक्रतुर वैश्य पार्थिवौ राजोवाचा भगवम् स्वामहम प्रष्टुमिच्छाम्येकं वदस्वत दुःखाय यन्मे मनसः स्वचित्ताय विना ममत्वं गत्त राज्यस्य राज्याङ्गेश्व किलेश्वपि जानतोपि यथाज्ञस्य किमे आयम च निकृत्ता पुत्रायर दारायर वृत्य इस्ततोलजिता स्वजनेना च संत्यक्ता स्तेशु हार्दी तथा प्यति एवमेशत तथाहम च द्वावप्त्यंतदुखितो द्रुष्टदोषे पि विषये ममत्वा कृष्टमानसो तक्कि मेतन महाभागर यन्मोह ज्ञानिनोरपि ममास्य च भवत्तेशा विवेकांदस्य मूढता ऋषिवाच ज्ञानमस्तोषोचरे विषयाच पृथक चंप्क्ृथक् दिवांधा प्राणि केचिदरात्र परे केचिदिवा तथा रात्रौ प्राणिस्तु्यदृष्ट ज्ञानो मनुजा सत्यम किं ते नहि केवलम यतो हि ज्ञानिन सर्वे पशु पक्षी मृगादयः ज्ञानं च तन्मनुष्यणां यत्तेषां मृगपक्षिणां मनुष्यणां च यत्तेषां तुल्यमन्यत् ज्ञाने भी सति पश्यैतां पतगां च आवचंचुषु कणमोक्षाद्रुतां मोहत् पीड्यमानानपि पी क्षुधा मानुषा मनुजव्याघ्र साविलाशा सुतां प्रति लोभात्कारा नन्वेता किं न पश्यसि तथा मम ते मोहगर्ते निपातिता महामाया प्रभावेन संसारस्थिकारिणा तन्नात्र विस्मय कार्यो योग निद्रा जगत्पते महामेंचा तमूह्य जगत् चेतांसि देवी भगवती ही सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्य विश्व जगदेतराचरम सैषा प्रसन्ना वरदान नृण मुक्त साद्या पर मुक्तिर्हेतुभूता सनातनी बंध सैवा सर्वेश्वरेश्वरी। राजो वाचा। भगवन सवेरे राजोवाच सा देवी महामेतीन् ब्रवीति कथम उत्पन्न सा कर्मास्याश्च किम् द्विजः यत् प्रभावा च सा देवी यत् स्वरूपायदुभवत् तत् सर्वं श्रोतुम् इच्छामि त्वत्तो ब्रह्मविदाम् वरा ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समउत्पत्तिर्बहुधा तत मम ದೇವಾಂ ಕಾರ್ಯಸ್ಯರ್ಥವಿರ್ಭವತಿ ಸಾತ್ಪನ್ನೇತಿ ತಾ ಲೋಕೆ ಸಾಪ್ಯಭೀಯತೆ ಯೋಗ ನಿದ್ರಾಂ ಯುರ್ಜಗತ್ಯ ಆಸ್ಥೀಯ ಶಮಭತ್ ಕಲ್ಪನ್ ಭಗವಾನ್ ಪ್ರಭು ತದ್ ದ್ವಸುರೌ ಘೋರೌ ವಿಖ್ಯಾತೌ ಮಧುಕೈಟೌ ವಿಕರ್ಣಮಲೋಭೂತೌ ಹುಂ ಬ್ರಹ್ಮಣತೌ स कमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा सुरौ चौग्रौ प्रसुक्त चनादनम तुष्टावयोग निद्राताग्रहृदय स्थित विबोधनार्थय हरेर्नेकृताल विरीग्रात्रीं स्थित संहारकारिणी निद्रा भगवतीं विष्णुरतुला तेजस प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्याविशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं सृज्यते जगत् वया इतत् पाल्यते देवी त्वमत्सयन्ते च सर्वदा विश्रुष्टौ सृष्टि रूपात्वं स्थिति रूपा, रूपा च पालने तथा समृत्ति रूपांते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कािर्महारात्रिर्मोहरात्रिश दारुणा वस्वीरीं बुद्धिर्बोध बुद्धिर्बोधलक्षण लज्जा शांति तुष्टिस्व शातिषातिरव खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा शंखिनी चापिनी बाणाबूशुंडी पयुधा सौम्या सौम्यतराशेष सौम्येभ्यस्त सुंदरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलआत्मिके तस्य सर्वस्य या शक्ति सात्वं किं स्तुयसे मया यया त्वया जगत जगत् जगतपाताति यो जगत सोपि निद्रावशं नीतः कस्त्वं स्तोतु मिहेश्वरः विष्णु शरीरग्रहण महामीशान एव च कारितास्ते शक्तिमान भवेत स्तु शक्तिमा प्रभाव देवी संस्तुता मोहय दुरादर्शावसुर मधुकटभ प्रबोधम च जगत्स्वामी नीयतामच्युता लघु क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णु प्रबोधनादा निहंत मधुकैटभ ने बहुृद्यस्तो निर्गम्य दर्शने तस्थ ब्रह्मणों व्यक्तजन्मन उतस्थ जगन्नाथ स्थ मु जनादन एनवेशयना सदृशे चौ मधुकैटभौ दुरात्मतीपराक्रमौ क्रोधरक्नावत्तु ब्रह्मण जनिम सुक्ताय ततस्ताभ्याुयुधे भगवान्चवर्षसहसाणी बाहुप्रहरण विभु त्यतिबलोन्मत् तो महामयामोहितौ तो व्रियतामिति केशवम् केशवम श्रीभगवाच भेताम मे तुष्टौ मम वद्या किमने वरेनावृद्धिवृत मम ऋषिवाच वंचिताभ्यादा सर्वोमय जगद विलोक्यभ्या भगवान्कमेक्षण आवाम जहिन्न नोर्वी सलिल पीपुता ऋषिवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जघने शियसि तयोः एमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य देव्यास्तु भूयशृणु वदामि ते ऐम् जय जय श्री स्वस्ति श्री पुराणे स्वस्तिश्रीमकेयपुराणे देवी महात्म्ये मधुकैटभवधो नाम पद्मय आहुति ओम एं साय सायुधाई सशक्ति सपरिवार सवाहनाय ऐं बीजाधीष्ठा महाकाय महाआहुतिम समर्पयामी नमः स्वाहा इति देवी महात्म्ये भवधो नाम प्रद्मोद्याय सम्पूर्णम्